नमस्कार दोस्तों, स्वागत है आपका हमारे चैनल नीलकंठ ज्ञान में। शनिवार का दिन भगवान शनिदेव को समर्पित होता है और जो भी भक्त शनिवार के दिन शनिदेव की सच्चे मन से पूजा अर्चना और उनके मंत्रों का श्रवण या जाप करता है, उस व्यक्ति के ऊपर शनिदेव का आशीर्वाद और उनकी कृपा सदैव ही बनी रहती है। कहा जाता है कि जिन भक्तों पर शनिदेव का आशीर्वाद होता है वह रंग से राजा बन जाता है और उसके जीवन के सारे कष्ट और दुख दर्द शनिदेव हर लेते हैं। प्रिय भक्तों, आज हम आपको शनिदेव का ऐसा ही चमत्कारी मंत्र बताने जा रहे हैं जिसका पूरा 108 बार जाप या श्रवण करने से आपके परिवार व आपके संतान पर कभी भी किसी भी प्रकार का संकट या परेशानी नहीं आएगी। साथ ही इस मंत्र के प्रभाव से शनि के दोषों से भी मुक्ति मिलती है एवं भक्तों पर शनिदेव की कृपा सदैव ही बनी रहती है। मन चाहा फल प्राप्त होता है। माता पिता व बच्चों का स्वास्थ्य हमेशा ठीक रहता है। घर में हो रहे आपसी कलेश हमेशा हमेशा के लिए खत्म हो जाते हैं। व्यवसाय से लेकर छोटे बड़े हर कारोबार में उन्नति होती है। शनिदेव खुश होकर अपने भक्तों की सभी प्रकार की मनोकामनाएं पूरी करते हैं। बस आपको हमारे बताए हुए मंत्रों का जाप पूरा 108 बार या उससे भी ज्यादा कर सकते हैं। आप इस मंत्र को 108 बार जाप करते हैं तो भगवान शनिदेव आप पर अपनी कृपा दृष्टि बरसाते रहेंगे और आपके सभी बिगड़ते हुए कार्य भी बनने लग जाएंगे। साथ ही धन का ऐसा भंडार लगेगा कि वह शनिदेव की कृपा से कभी भी समाप्त नहीं होगा। बस आपको इस मंत्र का 108 बार जाप करना है। अगर आप किसी कारणवश इस मंत्र का जाप करने में असमर्थ हैं तो आप इस मंत्र को घर या दुकान में मोबाइल फोन पर चलाकर 108 बार जाप या श्रवण करें। साथ ही प्रिय भक्तों, यदि आप शनिदेव का आशीर्वाद अपने और अपने पूरे परिवार पर पाना चाहते हैं तो हमारे इस वीडियो को दिल से एक लाइक जरूर करें और हमारे चैनल नीलकंठ ज्ञान मंत्र को सब्सक्राइब करके कमेंट में जय शनिदेव अवश्य लिखें, जिससे शनिदेव के चरणों में आप सभी भक्तों की हाजिरी जरूर लग जाएगी। तो प्रिय भक्तों, शनिदेव का महामंत्र इस प्रकार है। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनंताय नमः। ॐ नीलांजनं समाभासं। रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि। अनंताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं नमामि। अनंताय नमः। ॐ। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतमं नमामि अनन्ताय नमः।